नमः शिशुर्मे नमः पदिनामे नमः बब्लुनायशाय नमः यवैदिने नमः अननांपते नमः हरिकेशाय नमः उमापदये नमः कृष्णायपते नमः भवेत्ये नमः जगदराय नमः ओम रुद्राय नमः अदित्याय नमः क्षेत्रपातये नमः सुदाय नमः महंताय नमः मननायनपते नमः रोहिताय नमः सौरदे नमः विष्णुपतये नमः मंत्रिणे नमः वाणिनाजाय नमः कक्षक्षणपतये नमः भवन्त्ये नमः वारसत्याय नमः औषधीपतये नमः उच्चशेषणाय नमः नक्षत्रे नमः पतिनापतये नमः कृतविताय नमः दावते नमः सत्यनपतये नमः समानाय नमः नवद्यायने नमः अवयद्ये नमः अमधिपतये नमः उगुबाहाय नमः निशंगिने नमः स्थिनस्तपतये नमः निशंगिने नमः विशुद्धिवासिने नमः भास्करणपतये नमः पंचते नमः परिपंचते नमः स्थायनपतये नमः विचारवे नमः परिचयाय नमः अरण्यपतये नमः शुल्कवभ्यो नमः गंगवभ्याय नमः विशंतपतये नमः असुभ्याय नमः भक्तिंचय नमः प्रकृत्यादपतये नमः उष्णिष्ये नमः गिरिचराय नमः कुलंचनापतये नमः विश्वमद्विद्वाय नमः धनविभूषाय नमः व्योमाय नमः अन्वतभ्योनाय नमः प्रतिदाभ्यो नमः वो नमः अच्युताय नमः विशब्दभ्यो नमः ओम व्योमाय नमः मनसाय नमः वीरद्वाय नमः विश्वरूपाय नमः भौमाय नमः अच्युतराय नमः विसर्गे नमः ओ नमः अशुभ्यो नमः शयनोभ्यो नमः ओमनाय नमः संपन्नाय नमः जगद्धराय नमः ओमाय नमः विष्णोद्नाराय नमः दिवग्वाय नमः ओमाय नमः सभ्यभ्यो नमः सभापतिभ्यो नमः ओनाय नमः अशभ्यो नमः अशपतिभ्यो नमः वो नमः अव्यम्भ्यो नमः विवन्द्योत्योभ्यो नमः व्यो नमः अभंग्यो नमः त्रिभुंगोभ्यो नमः वो नमः गकस्सोभ्यो नमः गणापतिभ्यो नमः गोमनाय नमः वात्रेभ्यो नमः व्रतापतिभ्यो नमः व्योमाय नमः गणभ्यो नमः गणपतिभ्यो नमः वो नमः निरुप्योभ्यो नमः विश्वरूप्योभ्यो नमः ओवरभ्यो नमः हरद्भ्यो नमः कक्षलभ्याय नमः ओम नमः रतिभ्यो नमः अरद्योभ्यो नमः वो नमः रतेभ्यो नमः रतापतिभ्यो नमः वो नमः सेनभ्यो नमः सेनभ्यो नमः वोमनभ्यो नक्षत्रेभ्यो नमः असग्रीवाय नमः वोमनमाय नमः रक्षभ्यो नमः रसनकारण्यो नमः वो नमाय नमः कुलभ्यो नमः कुरभ्यो नमः ओमाय नमः उष्णचभ्यो नमः ईषद्यभ्यो नमः वो नमः निष्कर्भ्यो नमः दासाय नमः वो नमः मुरगभ्यो नमः शनिभ्यो नमः वो नमः शुभ्यो नमः शुभ्रदेभ्यो नमः ओमनाय नमः भवहाय नमः ओम रुद्राय नमः ओम शार्वाय नमः पशुपते नमः नीलग्रीवाय नमः शीतकंठाय नमः कपार्दिने नमः व्यामगुप्तकेशाय नमः सहस्राक्षाय नमः शतद्वैन नमः गिरीशाय नमः शिपिष्टाय नमः विड़काय नमः विष्णुपते नमः सहस्राय नमः वामनामाय नमः ब्रोत्ये नमः वरशिष्णे नमः बुद्धाशाय नमः सहस्रवर्धने नमः अग्निग्राय नमः प्रथमाय नमः ओम अविनाशाय नमः अजिरनाय नमः अद्भ्याय नमः प्रथमाय नमः असुग्रीवाय नमः वामनाय नमः ब्रौत्ये नमः वार्षिणे नमः वृद्धाय नमः समृद्धिने नमः अग्रियाय नमः प्रथमाय नमः अशवे नमः अजिराय नमः शीघ्राय नमः शिव्याय नमः ऊर्ध्वराय नमः अवश्याय नमः स्तोत्रदीप्याय नमः ज्येष्ठाय नमः कनिष्ठाय नमः पूर्वजराय नमः अपजराय नमः मध्यमाय नमः अपकल्पाय नमः जहनाताय नमः बुद्धिमाय नमः
सोभ्याय नमः प्रतिस्वराय नमः ओम व्यामकेशाय नमः क्षेमाय नमः ऊर्ध्वराय नमः काल्याय नमः श्लोकाय नमः अपहाय नमः व्यामाय नमः कक्षकाय नमः श्रवाय नमः प्रीतिप्रश्रवाय नमः अशुशेषाय नमः असुवर्धनाय नमः ओम शूराय नमः अवंबिते नमः वर्षिणे नमः वर्मिणे नमः वरादुने नमः बाल्मिने नमः कवचिने नमः शत्रुताय नमः शत्रुसेवाय नमः दुदम्बियाय नमः अविहानाय नमः दुष्णवे नमः प्रमाशाय नमः ओम दूताय नमः ओम प्रतायिताय नमः निषंगिने नमः विशुद्धवदनाय नमः श्रीकेशाय नमः ऐनायदने नमः सायित्वाय नमः समनद्वाय नमः सुतादुताय नमः ओम प्राद्याय नमः कटक्षाय नमः नीप्याय नमः सूद्याय नमः संस्कराय नमः नाद्याय नमः वैशंताय नमः कपाल्याय नमः अपाटहाय नमः ओम वर्षककाय नमः ओम अपरजराय नमः ओम मेघलाय नमः ओम विद्युत्याय नमः इंद्रियाय नमः अदपदाय नमः वात्याय नमः ऋषिकेशाय नमः ओम रेशमाय नमः ओम वास्तवाय नमः वास्तुपाय नमः ओम सोमाय नमः महारुद्राय नमः ओम ताप्राय नमः ओम अरुणाय नमः ओम शृंगाय नमः ओम शंगाय नमः पशुपते नमः ओम उग्राय नमः ओम भीमाय नमः ओम अग्रदेवाय नमः ओम दारदेवाय नमः ओम होन्त्रे नमः अनियस्ये नमः वृक्षोभ्याय नमः ओम हरिकेशोभ्याय नमः ओम ताराय नमः ओम शांभवे नमः ओम महवे नमः ओम शंकराय नमः वयस्कराय नमः ओम शिवाय नमः ओम शिवतराय नमः ओम तीर्णताय नमः कलादिताय नमः ओम पारजन्याय नमः अवर्ध्याय नमः प्रतवरनाय नमः उत्तरनाय नमः अत्युच्चराय नमः अलद्याय नमः शार्षाय नमः ओम पिनन्याय नमः ओम पीकताय नमः ओम प्रावल्याय नमः ओम हिरण्याय नमः प्रथमाय नमः शिकलिकाय नमः क्षयाय नमः कपार्दिने नमः ओम पालास्तपुलस्ताय नमः ओम गोष्ठाय नमः ओम गृहाय नमः तलस्वाय नमः ओम गेहाय नमः कटक्याय नमः गौरगाय नमः प्रथमाय नमः विश्वस्याय नमः हंसपराय नमः ओम राजस्याय नमः सुष्माय नमः हरित्याय नमः लोपाय नमः उपल्माय नमः ओम ऊर्ध्वाय नमः पुरन्याय नमः कृष्णाय नमः पुरंदेशाय नमः अपपुराणमाय नमः अभिज्ञाय नमः अक्षत्राय नमः प्रदक्षाय नमः वोमनाय नमः गिरिभ्याय नमः देवनाभ्यो देवभ्यो नमः विशिक्षणाय नमः विशिक्षलोभाय नमः अन्वितभ्याय नमः अमितकोभाय नमः చిన్న గంజుడు దగ్గర ఓం శ్రీ గడంది గ్లాస్ పాలై శాస్త్ర ప్రచోదయ
మాల సుగంధాల పూసిన పూల పల్లకి మేళ కల్పించేరు కమనీయంగా శివుడాని లీలా వేదం శంభుని నాదం అందాల ఈ సుందర ధామం మంగి నేలకు నిచ్చనలేసే పావన పీఠము ఈ దినమే కాలం ప్రణవనాదముగా ఢమరుగమే గిరిగిరి మోగెనురా భూమి నుంచి గంగా దివికే పొంగెనురా నటరాజై శివుడే ఆడెనురా నమ శివాయ సిద్ధనమయ ఓ సిద్ధనమయ విశుద్ధనమయ పంచాక్షరి జప మంత్రమ పరమ శివాయ కైవల్యం కైలాసం నమ శివాయ గణపతికే సదా శివాయ పూర్ణం పరిపూర్ణం గురు పూర్ణమాయ సాధో జంగమాది దేవుడా శంభో శంకర హర లింగ రూపుడా సంచార జగతి నామతో నీవుడా ఆది అంతమేది నీకు లేదురా అన్యము నీవే భిన్నము నీవే ఆత్మము నీవే పరమాత్మము నీవే అఖిలాండం బ్రహ్మాండం నీ తాండవమే అతల సుతల పాతాళం నీ కీర్తనమే పగలు రేయి తీరాలకు వారధి నీవే ప్రళయ విలయ గమనాలకు సారథి నీవే సాధో జంగమాది దేవుడా శంభో శంకర హర లింగ రూపుడా బన్నీ మన దగ్గర పండ్లు కవర్ చాకి అతను చాలు कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्यकम् कौसल्या सुप्रजा राम पूर्वा संध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्यकम् उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु उत्तिष्ठोत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वज उत्तिष्ठ कमलाकान्त त्रैलोक्यं मङ्गलं कुरु मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम् मातः समस्त जगतां मधुकैटभारेः वक्षो विहारिणि मनोहर दिव्यमूर्ते श्रीस्वामिनि श्रितजनप्रियदानशीले श्रीवेङ्कटेश दयिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतु प्रसन्नमुखचन्द्रमण्डले विधिशङ्करेन्द्रवनिताभिरर्चिते वृषशैलनाथ दयिते दयानिधे अद्यादिसप्तऋषयः समुपास्य सन्ध्याम् आकाशसिन्धुकमलानि मनोहराणि आदाय पादयुगमर्चयितुं प्रपन्नाः शेषाद्रिशेखर विभो तव सुप्रभातम् पञ्चाननाब्ज भव षण्मुखवासवाद्याः त्रैविक्रमादिचरितं विबुधा स्तुवन्ति भाषापतिः पठति वासरशुद्धिमारात् शेषाद्रिशेखर विभो तव सुप्रभातम् ईषत्प्रफुल्लसरसीरुहनारिकेलभूगद्रुमादिसुमनोहरपालिकानाम् आवाति मन्दमनिलः सह दिव्यगन्धैः शेषाद्रिशेखर विभो तव सुप्रभातम् उन्मील्य नेत्र
पञ्चरस्था पात्रावशिष्टकदलीफलपायसानि भूत्वा सलीलमथ केलिशुकः पठन्ति शेषाद्रिशेखरविभो तव सुप्रभातम् तन्त्री प्रकर्षमधुरस्वनया विपञ्च्या गायत्यनन्तचरितं तव नारदोऽपि भाषा समग्रमसकृत्करचाररम्यम् शेषाद्रिशेखरविभो तव सुप्रभातम् भृङ्गावली च मकरन्दरसानुविद्धजनकारगीतनिनदैः सह सेवनाय निर्यात्युपान्तसरसी कमलोदरेभ्यः शेषाद्रिशेखरविभो तव सुप्रभातम् योषागणेन वरदग्निविमथ्यमाने घोषालयेषु दधिमन्थनतीव्रघोषाः रोषात् कलिं वदधते ककुभश्च कुम्भाः शेषाद्रिशेखरविभो तव सुप्रभातम् पद्मेशमित्रशतपत्रगतालिवर्गाः हर्तुं श्रियं कुवलयस्य निजाङ्गलक्ष्म्या भेरीनिनादमिव बिभ्रतितीव्रनादम् शेषाद्रिशेखरविभो तव सुप्रभातम् श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीमन्नभीष्टवरदाखिललोकबन्धो श्री श्रीनिवास जगदैकदयैकसिन्धो श्रीदेवतागृहभुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीस्वामी पुष्करिणिकाप्लवनिर्मलाङ्गाः श्रेयोर्थिनो हरविरिञ्च सनन्दनाद्याः द्वारे वसन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीशेषशैलगरुडाचलवेङ्कटाद्रिनारायणाद्रिवृषभाद्रिवृषाद्रिमुख्याम् आख्यां त्वदीयवसतेन निशं वदन्ति श्रीवेङ्कटाचलपते तव सुप्रभातम् सेवापरा शिवसुरेश कृशानुधर्मरक्षोऽम्बुनाथ पवमानधनाधिनाथाः बद्धाञ्जलि प्रविलसन्निजशीर्षदेशाः श्रीवेङ्कटाचलपते तव सुप्रभातम् घाटेषु तेदिह गराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः स्वस्वाधिकारमहिमाधिकमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् सूर्येन्दुभौमबुधवाक्पतिकाव्यसौरिस्वरभानुकेतुदिविषत्परिषत्प्रधानाः त्वद्दासदासचरमावधिदासदासाः श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वत्पादधूलिभरितस्फुरितोत्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः कल्पागमाकलनयाकुलतां लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् त्वद्गोपुराग्रशिखराणि निरीक्षमाणाः स्वर्गापवर्गपदवीं परमाश्रयन्तः मर्त्या मनुष्यभुवने मतिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीभूमिनायकदयादिगुणामृताब्धे देवाधिदेव जगदेकशरण्यमूर्ते श्रीमन् अनन्तगरुडादिभिरर्चिताम्भे
श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीपद्मनाभ पुरुषोत्तम वासुदेव वैकुण्ठमाधव जनार्दन चक्रपाणे श्रीवत्सचिह्न शरणागत पारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् कन्दर्पदर्पहर सुन्दर दिव्यमूर्ते कान्ताकुचाम्बुरुह कुत्मललोल दृष्टे कल्याण निर्मल गुणाकर दिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् मीनाकृते कमठकोल नृसिंहवर्णिम् स्वामिन् परश्वथ तपोधन रामचन्द्र शेषांश रामयदुनन्दन श्रीवेङ्कटाचलपते तव सुप्रभातम् लीलालवङ्गधनसार सुगन्धितीर्थम् दिव्यं वियत्सरिति हेमघटेषु पूर्णम् धृत्वाद्यवैदिकशिखामणयः प्रभृष्टा तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् भास्वानुदेतिरिकचानि सरोरुहाणि सम्पूरयन्ति निनदैकबुभो विहङ्गाः श्रीवैष्णवा सततमर्पितमङ्गलास्ते धामाश्रयन्ति तव वेङ्कट सुप्रभातम् ब्रह्मादयः सुरवराः समहर्षयस्ते सन्तः सनन्दन मुखास्तव योगिवर्याः धामान्तिके तव विमङ्गलवस्तु हस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवास निरवध्य गुणैकसिन्धो संसारसागर समुत्तरणैकसेतो वेदान्त वेद्य निज वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवास निरवध्य गुणैकसिन्धो संसारसागर समुत्तरणैकसेतो वेदान्त वेद्य निज वैभव भक्त भोग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमयस्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते इत्थं वृषाचलपतेरिह सुप्रभातम् ये मानवः प्रतिदिनं पठितुं प्रवृत्ताः तेषां प्रभातसमयस्मृतिरङ्गभाजां प्रज्ञां परार्थसुलभां परमां प्रसूते कमलाकुचूचुककुङ्कुमतो नियतारुणतातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते कमलाकुचूचुककुङ्कुमतो नियतारुणतातुलनीलतनो कमलायतलोचनलोकपते विजयी भव वेङ्कटशैलपते सचतुर्मुख षण्मुख पञ्चमुख प्रमुखाखिल दैवतमौलिमणे शरण
गणपतिगुम्भवामहे कविं कवीनामुपमश्रवस्तमम् ज्येष्ठराजं ब्रह्मणस्पदानः शृण्वन्नोतिभिः सीदसादनम् श्रीमहागणाधिपतये नमः। अस्य श्रीरुद्रस्य प्रश्नस्य अघोर ऋषिः अनुष्टुप्छन्दः सङ्कर्षणमूर्तिस्वरूपो योऽसावादित्यः परमपुरुषः स एष रुद्रो देवता अग्निश्चतुजलमायाविष्टकाया गुंसतरुद्रीये जपाभिषेके विनियोगः। नमः शम्भवे च अग्निहोत्रात्मने अङ्गुष्ठाभ्याम् नमः। मयो भवेद दर्शपूर्णमासात्मने तब्जरीभ्याम् नमः। नमः शङ्कराय च चातुर्मास्यात्मने मध्यमाभ्याम् नमः। मयस्कराय च विरूढपशुबन्धात्मने अनामिकाभ्याम् नमः। नमः शिवाय च ज्योतिष्ठोमात्मने कनिष्ठिकाभ्याम् नमः। शिवधराय च सर्वकृत्वात्मने करतलकरपुष्ठाभ्याम् नमः। नमः शम्भवे च अग्निहोत्रात्मने हृदयाय नमः। मयो भवे च वर्षपूर्णमासात्मने शिरसे स्वाहा। नमः शङ्कराय च चातुर्मास्यात्मने शिखायै वषट्। मयस्कराय च विरूढपशुबन्धात्मने कवचायहम्। नमः शिवाय च ज्योतिष्ठोमात्मने नेत्रत्रयाय वौषट्। शिवधराय च सर्वज्ञत्वात्मने हस्ताय फट्। ऊर्ध्वस्वरोमिति दिग्बन्धः ध्यानम् आपातालनभस्तरान्तभुवनब्रह्माण्डमाभिस्फुरत् ज्योतिष्पाटिकलिङ्गमौलिविलसत्पूर्णेन्दुवान्तामृतैः हस्तोनाप्लुतमेकनीशमनिशं रुद्रानुवाकाञ्जपन् ध्याये दीक्षितसिद्धये ध्रुवपदं विप्रोऽभिषिञ्चेत् शिवम्। ब्रह्माण्डं व्याप्तदेहा भसितहिमरुचा भासमाना भुजङ्गैः कण्ठे कालाः कबद्धाः कलितशशिकलाश्चण्डकोदन्नहस्ताः त्र्यक्षा रुद्राक्षमालासुरयतवपुरस्याम्भवामूर्तिभेदाः रुद्राश्री रुद्रलोकप्रकटितविभवानस्मयच्छन्तु सौख्यम्। ॐ नमो भगवते रुद्राय। ॐ नमस्ते रुद्रमन्यव उतो वैषवे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुपदे नमः। या तैषः शिवतमा शिवं भगोवते धनुः। शिवाचरम्या यातपदया न रुद्रमृडया। या ते रुद्रशिवा धनुर्घोरा पापनाशिनी। यानस्तनुभाषन्तमया गिरिशन्ताभिजागसीः। यामिषं गिरिशन्तहस्ते बिभर्षस्तवे। शिवाङ्गिरित्वतां गुरुमाहि पुंसे पुरुषं जगत्।
शिवेन वचसा त्वागिरिजाक्षावदामसि यथा नः सर्वमिज्जगदयक्ष्मकं सुमना असत् अध्यवो जगधिभक्ता प्रथमो देव्याभिषक् अहेवश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असंयस्ताम्र अरुण उत बभ्रुः मङ्गलः ये देवागुं रुद्रा अभितो दीक्षस्युताः सहस्रजो वैशाखं हेरयीमहे असंया भद्रप्रतिनीलग्रीवाविलोहितः उदैनं गोपा अदृशन्नदृशन्नुदहार्यः उदैनं विश्वाभूतानि सदृष्टो मृडयादिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मेढुषे अधो ये अस्य सत्त्वानो हन्तेभ्यो नमः प्रपञ्चधन्वनस्त्वमभयोराग्नियोर्जाम् याश्च देहस्य इह वर्पदाता भगवो मम अवदत्यधनुष्वकं सहस्राक्षसुते शुभे विशीयशय्यानां मुखाशिवो नस्तु मनो भव विद्यन्धनः कपद्दिनो विषय्यो बाणवागुं पुता अनेशन्धस्येषव आपुरस्य विसङ्गतिः याते हेतन्मेषुष्टमहस्ते बभूव वेधनः तयास्मानविश्वतस्त्वमयक्ष्मया परिद्धुजा नमस्ते अस्त्वायुधायानातताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्यां नवधन्वने परिते धन्वनो हेतिरस्मान् वृणक्तुभिस्वतः अधो यैषुधिस्तभारे अस्मन्निधेहितम् नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय प्रियंवराय त्रिपुरान्तकाय त्रिराग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः स्वस्मिञ्जराय श्रीमते पतीनां पतये नमो नमो बभ्रुषाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशाय भीतिने पुष्टानां पतये नमो नमो भवस्येत्यैरकां पतये नमो नमो रुद्राय दकालिने क्षेत्राणां पतये नमो नमः सूताय हंसाय वनानां पतये नमो नमो रोहिताय कपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय दक्षाणां पतये नमो नमो भवन्तये वारिवस्तुताय औषधीनां पतये नमो नम उच्चैर्भोगाय क्रन्दयते भक्तीनां पतये नमो नमः कृत्स्रवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय व्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने सेनानां पतये नमो नमो निषङ्गिन युजवते तस्कराणां पतये नमो नमो वञ्चदेव विवञ्चते सायूनां पतये नमो नमो निजेदवे परिजनायारण्यानां पतये नमो नमः शिवकामिभ्यो युधागुंसभ्यो मुष्णवां पतये नमो नमो शिवभ्यो नक्सञ्जरेभ्यः प्रकुन्दानां पतये नमो नमः पुष्णीगिरे गिरिजराय कुरुञ्जानां पतये नमो नमः युवभ्यो धन्वानिभ्यश्च वो नमो नमः आतङ्कानेभ्यः प्रतितधानेभ्यश्च वो नमो नमः आयक्षभ्यो विदुभ्यश्च वो नमो नमोऽस्यभ्यो विद्यभ्यश्च वो नमो नमः आदिरेभ्यश्च यानेभ्यश्च वो नमो नमः स्वभ्यो जाग्रभ्यश्च वो नमो नमस्तिष्ठभ्यो धावद्भ्यश्च वो नमो नमः स्वभाभ्यः स्वभावदिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपरिभ्यश्च वो नमः
नमः व्याधिभ्यो विविध्यन्तेभ्यश्च वो नमो नमः उगणाभ्यश्च कुम्भकेभ्यश्च वो नमो नमो वृक्षेभ्यो वृक्षपतिभ्यश्च वो नमो नमो प्राणेभ्यो प्रातपतिभ्यश्च वो नमो नमो गणेभ्यो गणपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः खुल्लकेभ्यश्च वो नमो नमो रथिभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च राणिभ्यश्च वो नमो नमः शत्रुभ्यः सङ्ग्रहेतुभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कम्मारेभ्यश्च वो नमो नमः पुञ्जिष्ठेभ्यो यागेभ्यश्च वो नमो नमः इषुभ्यो धन्वभ्यश्च वो नमो नमो मृगयुभ्यः शनिभ्यश्च वो नमो नमः शब्दश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शिबिकण्ठाय च नमः प्रवर्तिने च व्यप्रदेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिजाय च शिबिभिष्टाय च नमो मेघुष्टमाय च शुभते च नमो ह्रस्वाय च वामनाय च नमो बृहदे च वर्षीयसे च नमो वृद्धाय च संवृद्धये च नमो अग्र्याय च प्रथमाय च नमो आशवे च जगाय च नमः श्रीप्रियाय च दीर्घाय च नमः ऊर्जाय च वस्त्रम्याय च नमः स्रोतस्याय च दीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च प्रगल्भाय च नमो जघन्याय च बुद्धियाय च नमः स्वाभ्याय च प्रतिसंध्याय च नमो याम्याय च क्षेम्याय च नमो उर्भव्याय च खल्याय च नमः श्रोत्याय च प्रधान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुषेणाय च आशुरथाय च नमः शूराय चामभिन्नते च नमो भन्द्रे च वरोधिने च नमो बिल्मिने च वज्रे च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्राय च हनन्याय च नमो धृष्णवे च प्रभृताय च नमो धूताय च प्रहिताय च नमो निषङ्गिने च शुभिमते च नमः स्वेक्षेषवेनादिधे च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पक्षाय च नमः कात्याय च नीत्याय च नमः सूर्याय च सदस्याय च नमो राजाय च वैशन्ताय च नमः कोप्याय च भट्याय च नमो वर्ष्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च नमः ईन्द्रियाय च कप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुराय च नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च नमः शृङ्गाय च पशुपतये च नमः रुद्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो अग्रे च हनीयसे च नमो वृक्षेभ्यो हरिवेशेभ्यो नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवकराय च नमस्तीक्षाय च कूल्याय च नमः भार्याय च भार्याय च नमः प्रकरणाय च वत्करणाय च नमः आराध्याय च आराध्याय च नमः शिष्याय च धेन्याय च नमः शिरस्याय च प्रभाज्याय च नमः हिरण्याय च प्रमथ्याय च नमः त्रिगंशिलाय च क्षयणाय च नमः कबद्धिये च पुलस्तये च नमो गोष्ठ्याय च गुह्याय च नमः सल्प्याय च केत्याय च नमः कात्याय च गह्वरेष्ठाय च नमो आहृदयाय च विवेष्ट्याय च नमः पारुन्ध्याय च रभिष्याय च नमः शिष्ट्याय च हरित्याय च नमो लोप्याय च लभ्याय च नमः ऊर्जाय च शून्याय च नमः पन्याय च वन्नभुज्याय च नमो रमाणाय च भिघ्नते च नमः आक्षिपते च प्रक्षिपते च नमो मत्स्येभ्यो देवानागुम्भवेभ्यो नमो निक्षीणकेभ्यो नमो विजन्भक्तेभ्यो नमः आनिर्हतेभ्यो नमः आमीभक्तेभ्यः ग्रापे अन्धसत्पते दरिद्रन्नीललोहिता येषाम् मरुषाणाम् येषाम् मधूनाम् नाभेर्मा नोमो येषाम् किञ्चनामवद
ते रुद्र शिवा तनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजी दयामामृणजीवसे इमानं रुद्राय तमसे कभक्तिने क्षयद्वीराय प्रभरामहे मत्यम् यथा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातरम् रुद्रारद्रातनामयस्तुधिक्षयद्वीराय नमसा विधेमते यत्सञ्जयाश्च मरुरायिरेभितातदस्यामनवरुद्रप्रणीतौ मानो महान्तमुदमानो अर्भणं मानरुक्रन्दमुदमानमुक्षितम् मानो धीः पितरं मोदमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्वोके तनये मानहायुषुमानोषुमानोऽस्येषुरीरिषः वीरान्मानो रुद्रः निवामधीर्भविष्मन्तो नमसा विधेमते आरात्ते गोघ्न उतपूरुषघ्ने जयद्वीराय सुम्भभस्मेते अस्तु रक्षाय वाधिरेव पुरोषधा जनस्यं वयच्छद्विवरः श्रुतङ्गत्तसदं युवानं जगन्न भीमपुटात्मभद्रम् पुरुडाजरित्वे रुद्रस्तवानो अन्यन्ते अस्मन्देव बन्धुदेनाः हरियो रुद्रस्य हेतुर्वृणत्वपरित्येषस्य अवस्थितामश्वमेध्वस्तोकायतनयाय मृडय निरुष्टमशिवतमशिवानः सुमना भव फलमे वृक्ष आयुधं विधाय कृत्यं वसान आजनपिनाकं विध्वगागहि विकिरितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोऽन्यमस्मिन्निवपन्पुताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधि सहस्राणि सहस्रयो ये रुद्राधिभूम्याम् तेषागं सहस्रयो जने मधन्वानि कन्मषि अस्मिन् महाचन्द्रवेन्दरिभे भवा अधि नीलग्रीवास्य दिगन्धाः सर्वा अधः क्षमाजलाः नीलग्रीवास्य दिगन्धादिवगुं हृद्वागुवस्याः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवाविलोहिमाः ये भूतानामधिपतयो विशिखासः कभक्तिनः ये अन्येषु विपतो जलाल ये पथां बहिरक्षय ऐलभृगायव्युधः ये तीर्थानि प्रचरन्ति शृणावन्तानि भङ्गिनः य एतावन्तस्तभूयागुंसस्कन्दिशो रुद्राविदस्थिरे तेषागुं सहस्रयो जये अभन्वानि तन्मसि लेवा रुद्रेभ्यो ये पृथिव्याङ्गे ये दिव्ये शामन्नं वा वर्षमिषभस्तेभ्यो दशप्रदेशेर्दशोदेशेर्दशोदेशेर्दशोदेशेभ्यो नभस्तेयं विश्वायश्च गात्रे शिरं भोजं भेदधानि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उन्मारुणमिव बन्धनान् मृत्योरुक्षीयमामृतात् यो रुद्रो अग्नौ यो अप्सु य ओषधीषु यो रुद्रो विश्वाभुवनाभिवेदतस्मै रुद्राय नमो अस्तु एते सहस्रमयुतं पाधामृत्योमर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वानवयजामहे मृत्यभे स्वाहा मृत्यभे स्वाहा प्राणानां ग्रन्थिरशिरद्रोमाविशान्तकः तेनान्येनाप्यायस्व नमो रुद्राय विष्णवे मृत्युं मे पाहि ॐ शान्तिः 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 ॐ विष्णु अरे ये पूले इसमें पूले पूले हैं
ఇది వేరే తాగు, వేరేది ఉన్నదా ఇస్తావు. ఎలా అది గంట దాన్ని ప్యాకింగ్ ఉన్నది, దాన్ని ఏం ముట్టినాను అది ఖరాబ్ అవుతుంది. ेश्चन्द्र महाधिवत्यञ्च मे मन्युश्च मे भामश्च मे वश्च मे भश्च मे देवाच मे महिमाच मे वरिमाच मे प्रतिमाच मे भस्माच मे द्वाभिजाच मे बुद्धञ्च मे बुद्धिश्च मे वित्तञ्च मे श्रद्धाच मे जगच्च मे धनञ्च मे वशश्च मे कृषश्च मे क्रीडाच मे मोदश्च मे जातञ्च मे जनिष्यमानञ्च मे शोकञ्च मे सुभृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भोगञ्च मे भविष्यच्च मे सुगंध में सुमधंज में अर्धंज में अर्धिष्ट में गुप्तंज में गुप्तिष्ट में मदिष्ट में सुमदिष्ट में संज में मयश्च में प्रियंज में रुकामश्च में कामश्च में सोमनसश्च में भद्रंज में श्रेयश्च में वस्यश्च में यशश्च में भगश्च में द्रविणंज में यन्ताज में भक्ताज में क्षेमश्च में धृतिश्च में विश्वंज में महश्च में संविच्च में ज्ञातंज में सूरश्च में प्रसोश्च में धीरंज में लयश्च में अतंज में मृगंज में रत्मंज में रामयश्च में देवादुश्च में दीर्घायुष्मंज में नक्षंज में भयंज में सुगंज में शयनंज में शोधाज में सुधीरंज में ऊर्ज में सौराज में भयश्च में रसश्च में घृतंज में मधुज में शक्तिश्च में समेतिश्च में कृषिश्च में वृष्टिश्च में जयत्रंज में औद्धृत्यंज में धयश्च में राजश्च में पुष्पंज में पुष्टिश्च में विभुज में प्रभुज में बहुज में भोजश्च में पूर्णंज में पूर्णकरंज में त्रिश्च में पूजवाश्च में अन्नंज में कृच्च में रीहयश्च में जवाश्च में मानाश्च में क्रियाश्च में मुद्राश्च में खल्वाश्च में गोधूमाश्च में मधुराश्च में प्रियंगमश्च में नमश्च में श्यामाकाश्च में दीवानाश्च में अस्माद में मृत्तिहाज में धनयश्च में पर्वताश्च में शिखराश्च में वनस्पतयश्च में हिरण्यञ्च में यश्च में श्रीगंज में तपश्च में श्यामञ्च में रोहंच में कृष्ण आवश्च में वीरश्च महोदयश्च में कृष्णभच्चंच में कृष्णभच्चंच में ग्राम्याश्च में पशवारण्याश्च यज्ञेन कल्पन्तां वित्तंच में वित्तश्च में भूतंच में भूतिश्च में वसच में वसलिश्च में ब्रह्मच में शक्तिश्च में भश्च में एवश्च में इतिश्च में गतिश्च में अग्निश्च महीन्द्रश्च मे सोमश्च महीन्द्रश्च मे समिताच महीन्द्रश्च मे सरस्वती च महीन्द्रश्च मे पूजा च महीन्द्रश्च मे बृहस्पतिश्च महीन्द्रश्च मे मित्रश्च महीन्द्रश्च मे वरुणश्च महीन्द्रश्च मे पुष्टा च महीन्द्रश्च मे धाता च महीन्द्रश्च मे विश्वश्च महीन्द्रश्च मे स्वलो च महीन्द्रश्च मे मरुतश्च महीन्द्रश्च मे विश्वे च मे देवा इन्द्रश्च मे पृथिवी च महीन्द्रश्च मे अन्तरिक्षं च महीन्द्रश्च मे त्योश्च महीन्द्रश्च मे दिशश्च महीन्द्रश्च मे मूर्धाच महीन्द्रश्च मे प्रजापतिश्च महीन्द्रश्च मे अगुंसुश्च मे रश्मिश्च मे दाभ्यश्च मे धिपतिश्च मौभागुंसुश्च मे अन्तर्यामश्च महीन्द्रमाजमश्च मे मैत्रावरुणश्च माश्विनश्च मे प्रस्थानश्च मे शुक्रश्च मे मन्धीरमाग्रजश्च मे वैश्वदेवश्च मे धमश्च मे वैश्वानरश्च मरुद्ग्रहाश्च मे दिग्राह्याश्च मे इन्द्राग्यश्च मे वैश्वदेवश्च मे मरुत्वदीयाश्च मे माहेन्द्रश्च आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे भौष्णश्च मे पात्रीपदश्च मे आनीयोजनश्च मे युद्धश्च मे बलिश्च मे वेदिश्च मे धिष्णयाश्च मे सुजश्च मे जमदाश्च मे प्रावाणश्च मे सर्वश्च नवनवाश्च मे धिगमनेच मे रोणकलशश्च मे वायुव्यानिच मे मोदभुश्च महाधारीयश्च महाग्नेयेर्घञ्च मे हरिद्वारञ्च मे गृहाश्च मे सदश्च मे पुरोराजाश्च मे पशवाश्च मे वबुधश्च मे स्वनागारश्च मे
अग्निश्च मे धर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे स्वमेधश्च मे पृथिवी च मे दितिश्च मे दितिश्च मे द्वौश्च मे चत्वरीरङ्गुलयोश्च मे यज्ञेन कल्पन्तामृश्च मे साम च मे सोमश्च मे यजुश्च मे दीक्षा च मे नपश्च मधुश्च मे मृदुञ्च मे होरात्रयोर्दृश्याभद्रधन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे द्विजमिश्च मे द्विजमी च मे द्विजमाश्च मे द्विजौही च मे पञ्चामिश्च मे पञ्चावी च मे द्विवत्सश्च मे द्विवत्सा च मे द्विजमाश्च मे द्विजौही च मे वष्टवा च मे वष्टौही च मगुक्षा च मे वधा च मघवश्च मे मेहश्च मे नड्वान् च मे देवश्च महायज्ञेन कल्पताम् प्राणायज्ञेन कल्पताम् अपानायज्ञेन कल्पताम् ज्ञानायज्ञेन कल्पताम् चतुर्यज्ञेन कल्पताम् श्रात्रं यज्ञेन कल्पताम् यज्ञेन कल्पताम् वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पताम् यज्ञो यज्ञेन कल्पताम् एकादश मे दशश्च मे पञ्चदश मे सप्तदश मे नवदश एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुष्षष्ठ मे अष्टौच मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मे साविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मे अष्टाचत्वारिंशच्च मे भाजश्च प्रथमश्च क्रतुश्च शुभश्च मूर्धानमियस्यान्तायनस्यान्तश्च भौमनश्च भुवनश्चाधिपतिश्च विधाने महान्मनर्यज्ञमेर्बृहस्पतिरुक्थामदायिषुं सुभक्तिस्य देवासो नमाजपतिर्मलनम्बायं मनुष्ये मधुजनिष्ये मधुवक्ष्यामि मधुमनिष्यामि मधुमतेयं देवेभ्यो वाचमुद्यानं सुश्रोधेण्यां मनुष्येभ्यः मा देवावन्तशोभायै पितरो नमो ॐ शान्ति शान्ति शान्तिः ॐ तत्संयोरावणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तुनः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् छन्दास्त्वद्विपदे सञ्जतस्पदे ॐ शान्ति शान्ति शान्तिः सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद तपोमिं विश्वतो भूत्वा अत्यतिष्ठद्दशाङ्गुलम् पुरुष एवेदकं सर्वं यद्भूतं यच्च भव्यम् उदामृतत्वस्येशानः विरन्धेनातिरोहति एतावानस्य महिमा अभोज्यायामश्च पुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतं दिवि त्रिपादोर्ध्वपुरैः पादोऽस्येह भवात् पुनः ततो विश्वं व्यक्रामद शासनानशने अभि तस्मात् विराटजायत विराजो अधिपुरुषः स जातोऽत्यलिप्यत पश्चाद्भो विमधो पुरः यत्पुरुषेण हविषा देवायज्ञमतन्वत वसन्तो अस्यासीदाज्यम् ग्रीष्मयुद्धः शरद्धविः सप्तास्यासन्परिधयः त्रिसप्तसमिधः कृताः देवायज्ञम् तन्वानाः अवध्वम् पुरुषम् पशुम् तञ्यज्ञम् बर्हिषि प्रोक्षन् पुरुषम् जातमग्रतः तेन देवा अयजन्त साध्यानिषयस्तये तस्मात् यज्ञात् सर्वहुतः सम्भृतम् राज्यम् अशोकस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्यास्तये तस्मात् यज्ञात् सर्वहुतः सजस्रामानि यज्ञे
छन्दागुंसि यज्ञिरे तस्मात् विहस्तस्मादजायत तस्मादश्वा अजायन्त ये देतो भयागतः गावो हयज्ञिरे तस्माज्जाता अयावयः यत्पुरुषं व्यदधुः प्रतिधा व्यकल्पयन् मुखं किमश्चकौ बाहो ताभोरोपादा उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्यः कृतः भूरोदस्य यद्वैश्यः पद्भ्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणात् वायुरजायत नाभ्या आसीदन्तरिक्षम् शेष्मार्जौ समवर्तत पद्भ्यां भूमिर्दिशस्रोत्रात् तथा लोकाम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वाभिमदनुयासे धाता पुरस्ताद्यमुदा जहार शक्रः प्रविद्वान् प्रतिशस्य तस्रः तमेवं विद्वानमृत इह भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि धर्माणि प्रथमान्याहम् ते हनागं महिमानः सजन्ते यत्र पूर्वे साध्याः सन्ति देवाः अभ्यः सम्भोतः पृथिव्यैरसात्या विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेति तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिम् मरीचीनां पदमिच्छन्ति मेधसः यो देवेभ्यागवति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमारुजाय ब्राह्मये ऋतं ब्राह्मं जनयन्तः देवाग्रे तदब्रुवन् यस्वैवं ब्राह्मणो विद्यात् तस्य देवा असंवदे श्रीकरे लक्ष्मीश्वपत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अस्य नव्यात्मम् इष्टं वनिषाण अमुं वनिषाण सर्वं वनिषाण तत्सञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् शन्नास्तु द्विपदे शञ्चतस्पदे ॐ शान्तिः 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 ॐ हिरण्यवर्णां हरिणीं सुपर्णरजतस्रजाम् चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावः तां महावः जातवेदो लक्ष्मीमनपगामिनीम् यस्यां हिरण्यं विन्देयं कामश्वं पुरुषानहम् अश्वपूर्वां प्रथमज्यां हस्तिनादप्रबोधिनीम् श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम् स्थितां हिरण्यप्राकारामार्द्राञ्जुलङ्गीं वृत्तां तर्पयन्तीम् पद्मे स्थितां पद्मवह्नां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियम्
लोके देवजुष्टामुदाराम् तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मेदुष्यतां त्वां वृणे आदित्यवर्णे तपसोऽधिजातो वनस्पतिस्तव वृक्षोऽधि ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम् मनसष्टाममाकोजं वाचः सत्यमधीमहे पशूनाकं रूपमन्नस्य हयश्री श्रयतां यशः तद्दमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं हासय मे कुले मातरं पद्ममालीम् आवस्रजन्तस्निग्धानि चिक्लीतवस मे गृहे निगदेवीं मातरं द्विजं वासय मे कुले आदां पुष्करिणीं पुष्टिं सुवर्णाम्